नियतिकृत नियम रहितां ह्लादैकमयीं अनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमादधति भारती कवेर्जयति। पूर्वदिने सामान्यनामकः अलङ्कारः विचारितः। अद्य क्रमः वर्तते विशेषालङ्कारस्य। अयं विशेषालङ्कारः त्रिविधः भवति। मम्मटेन प्रतिपाद्यते विना प्रसिद्धमाधारम् आधेयस्य व्यवस्थितिः एकात्मा युगपद्वृत्तिः एकस्यानेकगोचरा। अन्यत् प्रकुर्वतः कार्यम् अशक्यस्यान्य वस्तुनः तथैव करणं चेति विशेषः त्रिविधः स्मृतः। विशेषः अलङ्कारः त्रिविधः स्मृतः वर्तते। अस्य त्रयः प्रकाराः भवन्ति। तत्र प्रथमः विशेषः अलङ्कारः तत्र भवति यत्र प्रसिद्धम् आधारं विना एव कस्यचित् आधेयरूपस्य वस्तुनः विशेषरूपेण स्थितिः वर्ण्यते। लोके प्रसिद्धम् अस्ति यत् स पदार्थः आधेयः उच्यते। यह पदार्थः कुत्रचित् तिष्ठति। यथा लेखनी फलके तिष्ठति, आसने तिष्ठति, तदा लेखनी आधेय पदार्थः वर्तते। यत्र लेखनी तिष्ठति स आधार पदार्थः भवति, तब फलकः आधारः भवति। आधारं विना आधेयस्य व्यवस्था विशेष रूपेण स्थितिः न भवति। किन्तु अस्मिन् अलङ्कारे कस्यचित् वस्तुनः विशेष रूपेण स्थितिः प्रसिद्धम् आधारं विना एव वर्ण्यते। एवं प्रसिद्धस्य आधारस्य अभावेपि आधेयस्य या व्यवस्थितिः विशेष रूपेण स्थितिः अस्ति सा विशेषः उच्यते। विशेषनामकः अलङ्कारः उच्यते। द्वितीयः विशेषालङ्कारस्य भेदः अस्ति यत्र कश्चित् एकः पदार्थः एकात्मतया एकस्वरूपेण युगपद
अनेकेषु पदार्थेषु वर्तते। तो एकस्य कस्यचित् पदार्थस्य अनेक गोचरा अनेकेषु आधारेषु विषयभूता युगपद वृत्ति योगपद्येन विद्यमानता तत्रापि वृत्ति या वर्तते भवति विद्यमानता या भवति सा एकात्मा भवति एकस्वरूपेणैव भवति। एकः पदार्थः यत्र अनेकेषु आधारेषु योगपद्येन एकस्मिन्नेव काले एक रूपतया वर्तते भवति तत् द्वितीयः विशेषः अस्ति। अर्थात द्वितीय विशेषालंकारे एकः पदार्थः अनेकेषु आधारेषु वर्ण्यते। स पदार्थः एक रूपेण एव अनेकेषु पदार्थेषु भवति पुनश्च योगपद्येन भवति युगपदेव भवति। एकात्मा वृत्ति वर्तते यस्य एक रूपतया वर्तमानता यस्य भवति। एकात्मा इति कथनेन यथा संख्यालंकारस्य उदाहरणे अतिव्याप्तिः न भवति एवं योगपद्येन युगपद इति कथनेन पर्यायालंकारे अस्य लक्षणस्य अतिव्याप्तिः न भवति। पर्यायालंकारे एकः पदार्थः अनेकेषु अधिकरणेषु पर्यायेण वर्तते एकस्मिन्नेव काले न भवति। यथा संख्यालंकारे कश्चन एकः पदार्थः अनेकस्मिन्नपि आधारे भवति किंतु तत्र एक रूपेण न भवति एकात्मतया वृत्तिः न भवति। अस्तु द्वितीयः विशेषालंकारः तत्र भवति यत्र एकस्य पदार्थस्य योगपद्येन एक रूपतया वृत्तिः वर्तमानता वर्ण्यते। तृतीयः विशेषः तत्र मन्यते यत्र कश्चित् कर्ता किंचित एकं कार्यं कर्तुं यत्नं करोति। कर्तुः यत्नस्य विषयः किंचित एकमेव कार्यं भवति किंतु कर्ता कदाचित् तेनैव एक कार्य विषयेन यत्नेन अशक्यम् अन्यत् अपि कार्यं संपादयति साधयति। तत्र तृतीयः विशेषालंकारः
भवति तर्हि उच्यते अन्यत् कार्यं प्रकुर्वतः प्रकर्षेण कुर्वतः साधयतः कस्यचित् कर्तुः अशक्यस्य अन्यवस्तुनः अन्यस्य कार्यस्य तथैव करणं तेनैव प्रकारेण करणं तृतीयः विशेषः अस्ति। कश्चित् कर्ता किंचित् कार्यार्थं यत्नं करोति इदं कार्यं मम सिद्ध्येत् इति यत्नं करोति तेन यत्नेन अभीष्टं यत् वर्तते कार्यं तत्तु सिद्ध्यत्येव किन्तु तेनैव यत्नेन तस्य अपि कार्यस्य सिद्धि जायते। यत् कार्यं पूर्वं वक्त्रा चिन्तितं न आसीत् वक्त्रा कर्तुमपि न अभीष्टम् आसीत् किंच अशक्यम् आसीत् तस्य सामर्थ्येन कर्तुं योग्यं न आसीत् एतादृशस्य कार्यस्य सम्पादनं करोति। यथा कश्चित् केनचित् उक्तः त्वं रजतम् आनय किन्तु रजतानयनाय यः यत्नः तेन पुरुषेण कृतः तेनैव यत्नेन तेन कनकं हीरकं वा लब्धं साधितं एतादृशं यत्र वर्णनं भवति तत्र तृतीयः विशेषालंकारः भवति। एषां त्रयाणां विशेषाणाम् उदाहरणं क्रमेण काव्यप्रकाशकृता प्रदर्श्यते। प्रसिद्धाधार परिहारेण यत् आधेयस्य विशिष्टा स्थितिः अभिधीयते स प्रथमः विशेषः। प्रसिद्धस्य आधारस्य परित्यागेन आधेयस्य या विशिष्टा स्थितिः यत् अभिधीयते तत् अभिधानं तत् प्रतिपादनं स प्रथमः विशेषः अस्ति। उदाहरणं दीयते दिवमपि उपयातानाम् आकल्प मनल्प गुणगणा येषां रमयन्ति जगन्ति गिरः कथम इह कवयो न ते वन्द्याः। अत्र कवीनां प्रशंसा वर्तते। उच्यते कि ते कवयः इह संसारे कथम न वन्द्याः सन्ति कथम न वन्दनीयाः सन्ति अवश्यं वन्द्याः सन्ति। के कवयः त येषां कवीनां गिरः वाण्यः काव्यरूपाः गिरः वाण्यः जगन्ति सकलानि भुवनानि सर्वान् लोकान् रमयन्ति आह्लादयन्ति। तो येषां काव्यरूपाः वाचः समस्तानि जगन्ति
रमयन्ति ते कवयः कथम न बन्द्याः सन्ति अवश्यं बन्दनीयाः ते सन्ति। त केषां कवीनां तद्दिवम् अपि उपयातानां ये कवयः दिवम् अपि गताः स्वर्गम् अपि गताः। अपि शब्देन ये कवयः ये सत्कवयः महाकवयः जीविताः सन्ति अस्मिन् संसारे सन्ति तेषां गिरः जगन्ति आह्लादयन्ति अत्र आश्चर्यं नास्ति। किन्तु यदा कवयः स्वर्गं गच्छन्ति तद्दिवम् अपि स्वर्गम् अपि उपयातानां गतानां स्वर्गस्थानामपि शरीरं परित्यज्य स्वर्गं सेवमानानामपि येषां कवीनां गिरः जगन्ति रमयन्ति। कीदृशः गिरः सन्ति तो आकल्पम् अनल्पगुणगणाः अनल्पाः बहवः सन्ति गुणानां गणाः। यासु ताः गिरः ईशां कवीनां काव्यरूपासु वाणीषु अनल्पाः गुणगणाः सन्ति। बहवः गुणगणाः सन्ति और ये दिवं प्राप्ताः तेषाम् अनल्पगुणगणाः गिरः आकल्पम् कल्पपर्यन्तं कल्पस्य यावत् अन्तः न भवति तावत् कल्पान्तं यावत् संसारं रमयन्ति आह्लादयन्ति यतः ते कवयः वन्द्याः सन्ति। अत्र लोके आधारः यः वर्तते तर्हि कवीनां गिरः तो गिरः आधेयभूताः सन्ति। यतः ते गिरः पूर्वं कविषु आसन् काव्यरूपाः गिरः कविषु आसन्। तो गिराम् आश्रयभूताः ये कवयः सन्ति ते इदानीं जगति न सन्ति। तो गिरां प्रसिद्धः यः वर्तते आधारः कविरूपः तम आधारं विना एव अत्र संसारे आधेयभूतानां गिरां काव्यरूपाणां वचनानां स्थितिः यत्र वर्णिता। कविषु प्रसिद्धं वर्तते यत् काव्यस्य आधारः कविः एव भवति। काव्यं भवति शब्दरूपं तो गिरः याः सन्ति विशिष्टार्थ प्रतिपादकाः ये शब्दाः सन्ति रमणीयार्थ प्रतिपादकाः ये शब्दाः सन्ति ते एव काव्यपदेन व्यपदिश्यन्ते। अतः ते शब्दरूपाः काव्यपदवाच्याः गिरः अत्र विशेष रूपेण तिष्ठन्ति। यद्यपि तासां प्रसिद्धः आधारः यः वर्तते कविः स इदानीं नास्ति दिवं गतः।
एवं कवि रूपः जः कवि प्रसिद्धा आधारः वर्तते यः काव्यस्य तम विनायपि काव्यस्य अथवा आधेयभूतानां गिराम अवस्थितिः अत्र वर्णिता अतः विशेषालंकारः वर्तते। वस्तुतस्तु अत्र गिराम वचनानां मुख्यः आधारः आकाशः भवति। यतो हि शब्दगुणकम् आकाशम् उच्यते, शब्दगुणः आकाशः उच्यते, तर्हि आकाशरूपः आधारः अस्ति। अतएव काव्यशब्दरूपाः आधेयाः सन्ति। किन्तु अत्र कविना आकाशगतं यत् आधारत्वम् अथवा आकाशरूपः यः वर्तते आधारः, कविरूपः यः वर्तते आधारः, तयोः अभेदं मत्वा कविः अत्र उक्तवान् यत् कविरूपम् आधारं विना आधेयस्य स्थितिः अत्र अस्ति। एवं अत्र प्रथमः विशेषः वर्तते, यतो हि अत्र कविरूपाणाम् आधाराणाम् अभावेपि कविरूपान् आधारान् विनापि तदाधेय भूतानां काव्यरूपाणां गिराणां विशेष रूपेण स्थिति वर्णिता। यतो हि आधारं विना गिरां स्थितिः दयनीया नास्ति, विशिष्टा वर्तते। कविरूपः आधारः यदा आसीत् तदापि एताः काव्यरूपाः गिरः जगन्ति रमयन्ति स्म। इदानीं कविरूपः आधारः नष्टः, तदापि पूर्ववदेव एताः काव्यरूपाः आधेयभूताः गिरः जगन्ति रमयन्ति। अतः विशिष्टा स्थितिः वर्तते, आधारं विनैव स्थितिः अस्ति। अतः विशेष रूपा स्थितिः अत्र काव्यरूपाणाम् आधेयानां वर्णिता अस्ति। द्वितीयः विशेषः तत्र भवति यत्र एकमपि वस्तु यत् एकेनैव स्वभावेन युगपत् अनेकत्र वर्तते, अनेकस्मिन् आधारे विद्यते भवति, स द्वितीयः अस्ति। तस्य उदाहरणं सावसई तुझ्य इति प्राकृतगाथा दीयते। संस्कृतच्छाया इयम् अस्ति, सा वसति तव हृदये सैवाक्षिषु सा च वचनेषु अस्मादृशीनां सुंदर अवकाशः कुत्र पापानाम्। अत्र काचन नायिका अथवा नायिकाः स्ववल्लभं पतिं प्रति कथयन्ति यत् स वल्लभः यः वर्तते स सपत्नीषु
एकस्यां सपत्न्याम् अनुरक्तः अस्ति। एकः कश्चन पुरुषः तस्य अनेकाः पत्न्यः। तत्र काचन एका अतीव सुंदरी अल्पवयस्का वा स्यात्। तत्रैव स पुरुषः रमते अन्याः पुरातनीः नायिकाः प्रति तस्य अनुरागः नास्ति। स पुरातनीनां स्वभार्याणां कृते कदाचिदपि हृदये न चिन्तयति। तस्य नायकस्य हृदये सा एका एव तिष्ठति। अतः खिन्नाः याः सपत्न्यः सन्ति ताः तं पुरुषं प्रति कथयन्ति कि तव हृदये सा एव वसति, सा एव नायिका तव हृदये वसति, सा एव नायिका तव अक्षिषु तव नेत्रेषु वसति, सा एव नायिका तव वचनेषु वसति। अत्र यद्यपि नेत्रद्वयं भवति अतः अक्षिणो इति वक्तव्यम् आसीत्, किन्तु अक्षिषु इति बहुवचनं प्रयुक्तं। तस्य कारणं वर्तते यत् दर्शनव्यापाराः अनेकाः भवन्ति। तद्दर्शनव्यापारेषु विद्यमानं यत् वर्तते बहुत्वं तत् नेत्रद्वये आरोपितम्। अतएव अक्षिषु इति यत्र कथितम्। तो सा नायिका सा सपत्नी हृदये अक्षिषु वचनेषु च तिष्ठति योगपद्येन। यतो हि तस्य विषये एव त्वं चिन्तयसि, तस्याः एव विषये त्वं चिन्तयसि, तामेव पश्यसि, तस्याः एव विषये वदसि च। तो अस्मादृशीनां सुंदर अवकाशः कुत्र पापानाम्, अस्मादृशीनां पापानां पापयुक्तानां पापिनीनाम् अस्माकं तव हृदये तव नेत्रे तव वचने च कुतः अवकाशः भवेत्। यतो हि सा एव तु युगपद वर्तते। योगपद्येन सा हृदये नेत्रे वचने च तिष्ठति। अतएव त्वम् अस्मादृशां विषये, त्वम् अस्माकं विषये न किमपि वक्तुं पारयसि, न द्रष्टुं पारयसि, न च विचारयितुं चिन्तयितुं शक्नोषि। अतः यतो हि योगपद्येन सा तव हृदये नेत्रे नेत्रद्वये वचने च तिष्ठति। सर्वेषु दर्शनेषु विषयः सा एव सपत्नी भवति। तव वचनानामपि विषयः सा एव सपत्नी भवति। एवं तव चिन्तनस्य विषयः, बुद्धेः विषयः सा एव भवति। अस्माकं कुत्रापि अवकाशः नास्ति। अत्र एका जा वर्तते सपत्नी कामिनी, सा एक रूपेण सपत्नीत्वेनैव सर्वत्र तिष्ठति। यतो हि
यदा सपत्नी विषये नायकः चिन्तयति तदापि दुःखं भवति, सपत्नीनां दुःखं भवति। यदा तां पश्यति नायकः तदापि दुःखं भवति। एवं तद विषये यदा वक्ति नायकः तदापि दुःखं भवति। एवं दुःखजनकत्वेन रूपेण सपत्नीत्वेन रूपेण सा एका नायिका अर्थात एकः सपत्नी पदार्थः जब वर्तते तो दुःखजनकत्वेन अनेकेषु आधारेषु गोचरः भवति, विषयः भवति। तो एकस्य योगपद्येन अनेक वृत्तिता अत्र वर्णिता अस्ति। एकस्य सपत्नी रूपस्य पदार्थस्य हृदय नेत्र वचन वृत्तिता एक रूपेणैव वर्णिता वर्तते, दुःखजनकत्वेनैव वर्णिता वर्तते, सपत्नीत्वेनैव वर्णिता अस्ति। अतः द्वितीयः विशेषालंकारः अत्र वर्तते। पुनः अग्रे उच्यते तृतीयः विशेषः, यत्र कश्चित् कर्ता किमपि एकं कार्यं कर्तुं यत्नं करोति किन्तु तेनैव यत्नेन तादृशस्यापि कार्यस्य सिद्धिं करोति यस्य कार्यस्य विषये पूर्वं चिन्तनं न आसीत् और तत्कार्यं तस्य सामर्थ्येन कर्तुम् अपि योग्यं नासीत्। उच्यते यदपि किंचित वस्तु रभसेन वेगेन आरभमाणः आरंभं कुर्वाणः तेनैव आरंभेन तेनैव यत्नेन अशक्यमपि कार्यान्तरम् आरभते कार्यान्तरं करोति सोपरो विशेषः सः अपरः विशेषः वर्तते, अपरः विशेषालंकारः अस्ति। तत्र उदाहरणं दीयते। स्फुरदद्भुत रूपमुत्प्रतापज्वलनं त्वां सृजतानवद्य विद्यं विधिना ससृजे नवो मनोभुः भुवि सत्यं सविता बृहस्पतिश्च। अत्र कश्चन कविः राजानम् उपश्लोकयति, स्तौति, कथयति, हे राजन्, विधिना विधात्रा ब्रह्मणा ससृजे सृष्टः कीदृशेन विधिना तर्हि उच्यते अत्र सृजता रचयता। किम रचयता? त्वाम रचयता। विधाता त्वाम रचयितुम पूर्वं यत्नं कृतवान्। कीदृशं त्वाम रचयितुं त उच्यते स्फुरदद्भुत रूपं। स्फुरत् वर्तते, प्रकाशमानं वर्तते, अद्भुतम् आश्चर्यजनकम् अद्वितीयम्
रूपम सौंदर्यम यस्य तम पुनः उत्प्रताप ज्वलनम उद्गतः अस्ति प्रताप रूपः ज्वलनः अग्निः यस्मात् तम उत्प्रताप ज्वलनम प्रतापिनम पुनः अनवद्य विद्यम अनवद्या निर्दोषा विस्मृत्यादि प्रमादादि दोषरहिता आयातयामा अनवद्या वर्तते अनवद्याः सन्ति विद्याः चतुर्दश अष्टादश वा विद्याः यस्य तम एतादृशं त्वां स्रष्टुं विधाता यत्नं कृतवान् विधाता पूर्वं चिन्तितवान् यत् अहम् एतादृशं राजानं रचयिष्यामि यस्मिन् राजनि अद्भुतं रूपं भवेत् तद्रूपं सर्वथा प्रकाशमानं विद्यमानं भवेत् यत्र प्रतापः भवेत् यत्र च ज्ञानमपि भवेत् अनवद्याः विद्याः अपि यत्र भवेयुः त एतादृशं त्वां स्रष्टुं विधात्रा यत्नः कृतः त्वामेव स्रष्टुं स आरब्धवान् एवं विधातुः यः यत्नः तस्य यत्नस्य विषयः त्वमेव आसीः किन्तु तेनैव यत्नेन विधात्रा त्रीणि कार्याणि कृतानि त्रीणि कार्याणि साधितानि तेनैव यत्नेन नवः मनोभूः ससृजे तेनैव यत्नेन स विधाता अभिनवं नूतनं कामदेवं सृष्टवान् कुत्र नूतनः स कामदेवः भुवि यः वर्तते त्वद्रूपेण यः भुवि वर्तते तो भुवि नूतनः कामः सत्यमेव सविता सूर्यः नवः सूर्यः एवं नवः बृहस्पतिश्च ससृजे सृष्टः कविः विवक्षति यत् त्वम् अद्भुत रूपः असि अतः त्वं नवः कामदेवः असि त्वम् उत्प्रताप ज्वलनः असि प्रतापवान् वर्तसे अतः त्वं पृथिव्याः द्वितीयः सविता वर्तते सूर्यः वर्तते अनवद्या विद्या वर्तते अतः त्वं बृहस्पतिः नूतनः बृहस्पतिः अस्मिन् भुवि असि अयं विवक्षितः अर्थः वर्तते भवान् काम सदृशः सूर्य सदृशः बृहस्पति सदृशः यतो हि द्वितीयत्वम् अत्र प्रतिपादितं द्वितीयः नवः नवः नव शब्द प्रयोगेन एतद् गम्यते कि पुरातनः तु अस्त्येव मनोभूः पुरातनः यस्त्येव सविता पुरातनः वर्तते एव बृहस्पतिः अतः एवं अत्र विशेषस्य तृतीयं लक्षणं संगच्छते विधातुः यत्नस्य
विषयः प्रकृतः राजा वर्तते। विधातुः यत्नस्य विषयः प्रकृतस्य राज्यः सृष्टिः अस्ति। किन्तु अनेनैव यत्नेन विधात्रा नवस्य कामदेवस्य नवस्य सूर्यस्य नवस्य बृहस्पतिश्च सृष्टिः कृता। एवं त्रयाणाम् एतेषां यत् करणरूपं कार्यं वर्तते, रचनारूपं यत् कार्यं वर्तते, तत् पूर्वं चिन्तितं न आसीत्। किन्तु तेनैव यत्नेन वेगेन विधात्रा रभसेन एतत्त्रयं सम्पादितम्। इत्थं यत्र एकेन यत्नेन अशक्यस्य कार्यान्तरस्य करणं वर्ण्यते, तत्र तृतीयः विशेषालङ्कारः भवति। इदं कार्यान्तरकरणं क्वचित् वाच्यं भवति। यथा यत्र ससृजे, अत्र सर्जनरूपं कार्यं यत् वर्तते तत् सृज धातुना वाच्यम् अस्ति। कार्यान्तरकरणं क्वचित् वाच्यं भवति। यथा अत्र ससृजे इति पदेन वाच्यं वर्तते। किन्तु क्वचित् कार्यान्तरकरणं व्यङ्ग्यं भवति। साक्षात् शब्देन निवेदितं न भवति, प्रकाशितं न भवति। तस्य उदाहरणं दीयते यथा वा। गृहिणी सचिवः सखी मिथः प्रिय शिष्या ललिते कलाविधौ करुणाभिमुखेन मृत्युना हर्ता त्वां बत किं न मे हृतम्। अत्र अजः मृताम् इंदुमतिं विलोक्य विलपति शोकाकुलः अजः गतप्राणाम् इंदुमतिं प्रति कथयति कि हे प्रिये, करुणाभिमुखेन, करुणारहितेन, दयारहितेन, मृत्युना, यमराजेन, कीदृशेन तत्त्वां हरता, त्वां हरता करुणाभिमुखेन मृत्युना किं किं न हृतं, सर्वं सर्वस्वम् एव तेन मृत्युना हृतं बत इति महत् कष्टं वर्तते। महतः कष्टस्य विषयः वर्तते। किं किं हृतं? तो गृहिणी हृता। गृहिणी या वर्तते पत्नी सा हृता। एवं सचिवः हृतः, अमात्यः हृतः, सखी हृता। पुनः ललिते कलाविधौ मिथः जा प्रिय सखी प्रिय शिष्या वर्तते, सा प्रिय शिष्या अपि हृता। ललिते मनोहरे कलाविधौ काम कलाविधि विषये प्रियभूता शिष्या हृता इति पद्यस्य अक्षरार्थः वर्तते। अजः वक्तुम् इच्छति यत् इंदुमती यमराजेन हृता, तर्हि इंदुमत्या सह मम गृहिणी, सचिवः, सखी, प्रिय शिष्या च हृता। इंदुमती मदीया गृहिणी वर्तते, पत्नी। तो इदानीम् अहं पत्नीहीनः जातः। पुनः
एषा सचिवा वर्तते, सचिवस्य यत् कार्यं भवति बुद्धिदानं परामर्शदानं, तत्पत्नी पतिव्रताया भवति, सा विपत्तौ बुद्धिदात्री भवति। अन्यत्र सर्वत्र कार्येषु मंत्रिरूपेण साहाय्यं करोति। अतः सचिव कर्मवत्वात् एषा मम सचिवः अपि आसीत्, पुनः सखी मित्रम् अपि वर्तते। और कामकला यदा भवति तदा कामकलायां यदा सा संकोचं करोति अथवा न जानाति, तदा अहं तां कामकलाम् अशिक्षयम्। अतः सा मदीया प्रिय शिष्या अपि वर्तते। एवं इंदुमत्यां हरितायां गृहिणी सचिवादीनामपि हरणं जातम् इति विवक्षति अजः। इह करुणाविमुखः यः मृत्यो वर्तते, तस्य यत्नः वस्तुतः इंदुमती हरणाय जातः। मृत्योः यत्नस्य विषयः वर्तते इंदुमती हरणम्, इंदुमती प्राण हरणम्। तस्य यत्नस्य विषयः सचिवादीनां हरणं नास्ति, गृहिण्यादीनां हरणं नास्ति, किन्तु मृत्युना तेनैव इंदुमती हरण विषयेण यत्नेन अशक्यानां गृहिणी सचिव सखी प्रिय शिष्यानामपि हरणं कृतम् इति यत्र विवक्षितम्। अतः अत्रापि तृतीयः वर्तते विशेषालङ्कारः। अत्र कार्यान्तरकरणं यदस्ति तत् व्यङ्ग्यं वर्तते। अत्र किं न मे हृतं, किं न मे हृतम् इति कथनद्वारा सूचितं यत् अन्यदपि सर्वं हृतं, गृहिण्यादीनामपि हरणं जातम् इति अत्र कार्यान्तरकरणं व्यञ्जनया प्रतीयते। एवं विशेषालङ्कारस्य तृतीयः यः प्रभेदः, तत्र कार्यान्तरकरणम् अशक्यस्य कार्यान्तरस्य साधनं क्वचित् वाच्यं भवति, क्वचिच्च व्यङ्ग्यं भवति। इदमेव प्रदर्शयितुम् उदाहरणद्वयं दत्तम्। एवं विशेषालङ्कारः त्रिविधः भवति। तत्र प्रथमः विशेषः अस्ति प्रसिद्धम् आधारं विना आधेयस्य विशेषरूपेण वर्ण्यमाना स्थितिः। एकस्यैव पदार्थस्य एकस्वरूपेण अनेकत्र अनेकेषु आधारेषु योगपद्येन वृत्तिः विद्यमानता द्वितीयः विशेषः वर्तते। एवं च किंचित कार्य साधन विषयेन यत्नेन अशक्यस्य पूर्वयत्ना विषयस्य कार्यान्तरस्यापि साधनं विशेषः उच्यते।
एवं त्रिविधः विशेषः अस्ति। अत्र मम्मटः वदति एवं विध विषये अतिशयोक्तिः एव प्राणत्वेन तिष्ठति। अतिशयोक्तिं विना एतादृशेषु स्थलेषु अलंकारत्वं न भवितुम् अर्हति। अतिशयिता उक्तिः अतिशयोक्तिः। अत्र अतिशयोक्ति शब्दस्य अर्थः योगार्थः वर्तते। अतिशयिता उक्तिः लोके कथनस्य या रीतिः वर्तते तत् अतिशया या उक्तिः वर्तते सा एव अत्र अतिशयोक्ति शब्देन उच्यते। पूर्वं तु अतिशयोक्तिः अलङ्कारः प्रतिपादितः स भिन्नः वर्तते। तत्रापि लोकातिशयेन उक्तिः भवति, किन्तु चमत्कारिणी लोकातिशयेन लोकोत्तरा उक्तिः तत्रापि भवति, किन्तु तत्र कश्चन विशेषः भवति। अलंकार परः अलंकार विशेषस्य बोधकः यदा अतिशयोक्ति पद शब्दः भवति तदा स योग रूढ़ः स्वीकरणीयः यथा पंकज शब्दः। तो अतिशयोक्ति इति पदम योग रूढ़्या अतिशयोक्ति नामकम अलंकार विशेषम बोधयति। किंतु अत्र अतिशयोक्ति शब्दस्य अर्थः वर्तते यौगिकः। अतिशयिता उक्तिः अतिशयोक्तिः, लोकोत्तरा उक्तिः, चमत्कारिणी उक्तिः या भवति सा एव एतादृशेषु स्थलेषु प्राणरूपेण तिष्ठति। कथयति कि ताम विना ताम लोकोत्तराम उक्तिम बिना अलंकारत्वा योगात् अलंकारत्वं न आगच्छति। यत्र उक्तौ अलंकारत्वम् आगच्छति तत्र कारणं वर्तते लोकोत्तरत्वं। लोकोत्तरा उक्तिः तत्र भवति। तो प्रायेण ताम विना अलंकारत्वा योगात् इति उच्यते। प्रायेण इति कथनस्य अभिप्रायः अस्ति स्वभावोक्तिः यः वर्तते तो स्वभावोक्तौ अलंकारे अतिशयोक्तेः अवसरः नास्ति। तो स्वभावोक्तिः या वर्तते तत्र अतिशयोक्तिः प्राणत्वेन न अवतिष्ठते। अतः प्रायेण इति पदम प्रयुक्तम। तो अतिशयोक्तिं विना अलंकारः न भवति, अलंकारत्वं न भवति। अत्र भामहस्य वचनं प्रमाणत्वेन उपन्यस्तं काव्यप्रकाशकृता सैषा सर्वत्र वक्रोक्तिः अनयार्थो विभाव्यते यत्नोस्याम कविना कार्यः कोलंकारो नया विना। सा एषा सा शब्देन यत्र अतिशयोक्तिः गृह्यते सा पूर्वं प्रतिपादिता या एषा वर्तते अतिशयोक्तिः सैव वक्रोक्तिः उच्यते। वक्रोक्तेः अतिशयोक्तेश्च न कश्चन भेदः अस्ति। वक्राचासो उक्तिः वक्रोक्तिः। तो उक्तो वक्रत्वं नाम लोकोत्तरत्वम् एव वर्तते। लोके या कथनस्य रीतिः वर्तते तद् भिन्नत्वम् अतिशयोक्तो भवति। यतः अतिशयोक्तिः वक्रोक्तिः अपि उच्यते। तो सा एव
अतिशयोक्ति रूपा या वक्रोक्ति वर्तते अथवा वक्रोक्ति रूपा या अतिशयोक्ति अस्ति सा सर्वत्र सर्वेषु अलंकारेषु तिष्ठति। अनया अतिशयोक्त्या यः अर्थः भवति स अर्थः विभाव्यते। यह अर्थः पुरातनः अपि भवति सर्वैः ज्ञातः अपि भवति सोऽपि अर्थः विशेष रूपेण ज्ञायते। सोऽपि अर्थः विभाव रूपतां प्राप्नोति रसम् अभिव्यनक्ति। पुरातनः सर्वैः ज्ञातः प्रसिद्धः अपि अर्थः यदि लोकोत्तरया चमत्कारिण्या उक्त्या प्रतिपाद्यते तदा सोऽर्थः रसस्य विभावतां प्राप्नोति। अर्थः विशेष रूपेण भावनीयः भवति। सहृदयाः तम् अर्थं भावयन्ति रसम् अनुभवन्ति च। एवं विभाव्यते विभावत्वेन ज्ञायते विशिष्ट रूपतया ज्ञायते सोऽर्थः अलंकृतत्वेन सोऽर्थः ज्ञायते। त अनया अर्थो विभाव्यते त यत्नोस्यां कविना कार्यः कविः यः वर्तते तेन कविना अस्यां वक्रोक्तौ वक्रोक्ति विषये अतिशयोक्ति विषये यत्नः कार्यः यतो हि कोऽलंकारो नया विना। अनया अतिशयोक्त्या विना कः अलंकारः स्यात् कश्चिदपि अलंकारः न भवेत्। एवं एतादृशेषु अलंकारेषु लोकाति क्रांता चमत्कारिणी उक्ति भवति। सा उक्ति वक्रोक्ति वर्तते। उक्ति वैचित्र्यम् एव वस्तुतः अलंकारः भवति। एवं विशेषालंकार प्रकरणे प्रसंगतः एतदपि मम्मटेन उक्तम्। इत्थं विशेषः त्रिविधः भवति। एतद् विषये प्रतिपादितम्। अद्य एतावत् एव।